गणेशजिना एकसो आठ नाम ओम विनाशकाय नमः ओम विघ्नराजाय नमः ॐ शिवप्रयाय नमः गौरीपुत्राय नमः गणेशराय नमः सार्वमिकाय नमः स्कंदग्रजाय नमः सर्वतनयाय नमः सृष्टिकर्त्रे नमः देवनोकार्जिताय नमः शिवाय नमः शूद्राय नमः बुद्धिप्रियाय नमः ब्रह्मचारिणे नमः शान्ताय नमः गजाननाय नमः दोमातुराय नमः भक्तविघ्नविनाशाय नमः एकदन्ताय नमः चतुर्बहवे नमः चतुराय नमः सङ्कितसंयुक्ताय नमः लम्बोदराय नमः शूर्पकर्णाय नमः हेरबाय नमः ब्रह्मावित्तमाय नमः कालाय नमः शुभगाय नमः शूराय नमः वागिशाय नमः सिद्विदायकाय नमः दूर्वाबेल्वप्रिया नमः कान्ताय नमः पापहरेण नमः कृतागमाय नमः समाहिताय नमः वक्रतुण्डाय नमः श्रीपदाय नमः सौम्याय नमः अव्याय नमः पूताय नमः दशाधक्षाय नमः द्विजप्रियाय नमः अग्निगर्वाच्छदे नमः गृहपतये नमः कामिने नमः समसूर्याग्ने नमः लोचनाय नमः पाशाङ्कोशधराय नमः चण्डाय नमः गुणातिताय नमः निरञ्जनाय नमः अकल्मषाय नमः स्वयंसिद्धय नमः सिद्धिमीपदाम्बुजाय नमः बीजपुरप्रियाय नमः अव्यक्ताय नमः वरद नम शाश्वत नम कृतिने नम विद्याय नम विभ नम गिणे नम इषुचापुते नम अब्जोत्पलकराय नम भक्तकाक्षितदात्रे नम अचु अच्युताय नम केवलाय नमः सिद्धिदाय नम सच्चिदानंद विग्रहाय नम ज्ञाने नमः मयायुताय नम ब्रह्मष्ठाय नम दाताय नम भयवर्जिताय नम प्र, भयदाय नम इन्द्रश्रीप्रदाय नमः वाणीबलप्रदाय नमः सर्वसिद्धिप्रदाय नमः श्रीशाय नमः श्रीपातस्तुतिहशहयषिताय नमः कुलोद्विभूते नमः जटिने नमः वमरेश्वराय नमः चण्डचूडाय च नमः नागोपवीत् तिने नमः श्रीकण्ठाय नमः रामाचिप्रदाय नमः वित्तने नमः स्थूलकण्ठाय नमः त्रैकत्रे नमः सामघोष्प्रियाय नमः अग्रण्याय नमः पुरुषोत्तमाय नमः स्थूलतुण्डाय नमः ग्रामण्यय नमः गणपाय नमः स्थिराय नमः वृद्धिदाय नमः व्यक्तमूर्तय नमः अमूर्तिकाय नमः पार्वतशङ्करोत्सङ्ग नमः खेलनोत्स्वललाय नमः समस्तजगदाधाराय नमः वरमुषकवाहनाय नमः हस्तचितय नमः प्रसन्नात्मने नम सर्विधिप्रदाय नमः ओं विनाशकाय नमः विघ्नराजाय नमः शिवप्रियाय नमः